राष्ट्रपतिः द्रौपदी मुर्मुः षट्सप्ततितमस्य स्वतन्त्रतादिवसस्य पूर्वसन्ध्यायाम् अद्य राष्ट्रं सम्बोधयिष्यति। राष्ट्रपतेः एतत् सम्बोधनं सायं 7 वादने आकाशवाण्याः समस्तैः सञ्जालैः प्रसारयिष्यते। एतद्धि दूरदर्शनस्य अपि सर्वासु वाहिनीषु प्रसारयिष्यते। स्वाधीनतायाः अमृतमहोत्सवस्य अन्तर्गतं प्रवर्तिते प्रतिगृहं त्रिवर्णिकध्वजः इत्यभियाने कोटिजनाः गृहेषु कार्यालयेषु च त्रिवर्णिकध्वजं दोधूयमानं कुर्वन्ति। देशस्य विभिन्नेषु भागेषु अभियानविषये जनेषु अतिशयः उत्साहः दृश्यते। विभाजनस्य विभीषिका स्मृतिदिवसः अद्य। विभाजनस्य अवसरे सोढानां यातनानां स्मरणार्थं परिपाल्यते एषः दिवसः। प्रधानमन्त्रिणा नरेन्द्रमोदिना 21-द्विसहस्रतमे वर्षे अस्य दिवसस्य परिपालनं घोषितम् आसीत्। देशस्य स्वतन्त्रता संग्रामस्य गाथां प्रतिगृहं प्रापयितुं दूरदर्शनेन एका विशिष्टा धारावाहिनी स्वराज भारत के स्वतंत्रता संग्राम की समग्र गाथा इत्येषा निर्मितास्ति। 75-अंकयुतायाः एतस्याः धारावाहिन्याः प्रसारणम् अद्य प्रभृति प्रति रविवासरं भविष्यति। अपि च विश्व बैडमिंटन विजेत्री स्पर्धातः पूर्वं भारताय आघातः। राष्ट्रमंडल क्रीडासु स्वर्णपदक विजेत्री पीवी सिन्धुः व्रणकारणात् प्रतियोगितायाः बहिर्भूता। अगस्त मासस्य 21तः प्रारप्स्यते प्रतियोगिता। अभिवादये, अहमस्मि दिव्यानंद झा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विशदीकृत्य। राष्ट्रपतिः द्रौपदी मुर्मुः षट्सप्ततितमस्य स्वतन्त्रतादिवसस्य पूर्वम् अद्य राष्ट्रं सम्बोधयिष्यति। राष्ट्रपतेः एतत् सम्बोधनं सायं 7 वादने आकाशवाण्याः समस्तैः सञ्जालैः प्रसारयिष्यते। राष्ट्रपतेः सम्बोधनमेतत् दूरदर्शनस्य अपि सर्वासु वाहिनीषु हिन्दी आङ्ग्लभाषयोः प्रसारयिष्यते। एतदनन्तरं सम्बोधनमेतत् दूरदर्शनस्य सर्वाभिः क्षेत्रीयवाहिनीभिः प्रादेशिकभाषासु अपि प्रसारयिष्यते। आकाशवाणीतः रात्रि 9:30 निजक्षेत्रीयसञ्जालेषु प्रादेशिकभाषाभिः राष्ट्रपतेः सम्बोधनस्य प्रसारणं करिष्यते। स्वाधीनतायाः 75-वर्षसम्पूर्त्यवसरे केन्द्रसर्वकारः अगस्त 13तः अगस्त 15 यावत् प्रतिगृहं त्रिवर्णिकः ध्वजः इत्यभियानं परिपालयति। प्रधानमन्त्री समस्ते देशे एतस्य अभियानस्य कृते देशवासिनां महदुत्साहं वीक्ष्य प्रसन्नतां प्रकाशयति। श्रीमोदी उक्तवान् यत् अस्मिन् अभियाने समाजस्य विभिन्नवर्गाणां जनैः भूरि संख्यायां सहभागितां कृत्वा कीर्तिमत्ता समर्जितास्ति। एषः उक्तवान् यत् स्वाधीनतायाः अमृतमहोत्सव परिपालनस्य एषः एकः उत्कृष्टारीतिः पद्धतिः च अस्ति। प्रधानमन्त्री सर्वान् अध्यर्थितवान् यत् ते हरघरतिरंगा.com इत्यत्र त्रिवर्णिकध्वजेन साकं नैजं चित्रं विनिमयीकुर्वन्तु। श्रीमोदी उक्तवान् यत् देशस्य जलस्थलनभस्सु त्रिवर्णकस्य दोधूयमानां स्थितिं वीक्ष्य भारतस्य प्रत्येकं जनाः उत्साहिताः सन्ति। प्रधानमन्त्री एतदपि उक्तवान् यत् त्रिवर्णकं सम्प्रति अतुलनीय सम्मानस्य एतदृश्यं भारतीयानाम् उत्साहम् उल्लासं च दर्शयति। प्रधानमन्त्री नरेन्द्र मोदी निज ट्विटर लेखायाम् एकं दृश्यांकनं विनिमयीकृतवान्। यस्मिन् दृश्यांकने भारतीय बालकानां त्रिवर्णिकध्वजं प्रति विशेषः अनुरागः सम्मानः च दृश्यते। జెండా ఎగురవేసేవాళ్ళు కానీ ఇప్పటి వరకు నేను దాన్ని చూడలేదు. ఈ హర్ఘర్ తీర కార్యక్రమం వల్ల దీన్ని నేను తాకగలుగుతున్నాను. నా చేతిలో దేశభక్తిని ఫీల్ అవ్వగలుగుతున్నాను. तिरंगा हर घर तिरंगा घर घर तिरंगा। देशस्य विभिन्नभागेषु प्रतिगृहं त्रिरङ्गध्वजः इत्यभियानं प्रवर्तते। अभियानस्य अन्तर्गतं केन्द्रीयमन्त्री निर्मला सीतारमणः बेङ्गलूरुनगरे त्रिवर्णिकध्वजं वितरितवती।
असमस्य गुवाहाट्याम् अपि प्रतिगृहं त्रिरङ्गध्वजः इत्यभियानोत्सवः परिपालितः। तत्र सीमासुरक्षाबलस्य भटैः स्वतन्त्रतायाः अमृतमहोत्सव समारोहस्य अन्तर्गतं सांस्कृतिककार्यक्रमाः प्रस्तुताः। अपरतः उत्तराखण्डस्य रुद्रप्रयागे स्वाधीनतायाः अमृतमहोत्सव समारोहस्य अन्तर्गतं जनपदप्रशासनेन आरक्षिप्रशासनेन च मिलित्वा त्रिवर्णिकध्वजस्य यात्रा आयोजिता। त्रिपुरायाः धलाई जनपदस्य डुम्बुर सरोवरे प्रतिगृहं त्रिरङ्गध्वजः इत्यभियानस्य उत्सवः दृष्टिपथम् आयातः। डुम्बुर सरोवरे भूरि संख्याकैः जनैः नौकासु त्रिरङ्गध्वजस्य उत्तोलनपूर्वकं नौयात्रा प्रवर्तिता। कार्यक्रमे मुख्यमन्त्री माणिक साहा अपि उपस्थितः आसीत्। विभाजनस्य विभीषिका स्मृतिदिवसः अद्य आयोज्यते। विभाजनस्य अवसरे सोढानां यातनानां स्मरणार्थं परिपाल्यते एषः दिवसः। प्रधानमन्त्रिणा नरेन्द्रमोदिना 21-द्विसहस्रतमे वर्षे एतस्य दिवसस्य परिपालनं घोषितम् आसीत्। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् क्रीडाक्षेत्रे भारतं न केवलम् ऐतिहासिकरूपेण उल्लेखनीयं प्रदर्शनं कुरुते, प्रत्युत तेषु क्षेत्रेषु अपि उत्कृष्टं प्रदर्शनं कुरुते, येषु पूर्वं भारतस्य परिचयः नैव आसीत्। सद्यः एव बर्मिंघमे आयोजितासु राष्ट्रमण्डलक्रीडासु सहभागं कृत्वा समागतानि भारतीयक्रीडादलानि निजे आधिकारिके आवासे सम्बोधयता श्रीमोदिना उक्तं यत् भारतीयनागरिकाः पूर्णरात्रिं यावत् जागरणं कृत्वा स्वीयक्रीडकानां विजयार्थ समर्थनपूर्वकं प्रार्थनां कृतवन्तः। तेन उक्तं यत् क्रीडासु वर्धमानायाः एतस्याः रुचिमत्तायाः श्रेयः क्रीडासु क्रीडकानाम् उत्कृष्टप्रदर्शनाय गच्छति। श्रीमोदी उक्तवान् यत् सः सर्वदा राष्ट्रमण्डलक्रीडकानां क्षमतायां पूर्णतया विश्वसिति स्म। देशः अद्य तेषां सफलतायाः उत्सवम् आमानयति। प्रधानमन्त्री एतदपि उक्तवान् यत् अद्य युवजनेषु क्रीडकानां सर्वेषु क्षेत्रेषु रुचिः वर्धते। अवधेयम् अस्ति यत् भारतीयक्रीडकैः बर्मिंघम राष्ट्रमण्डलक्रीडासु 22 स्वर्णपदकानि, 16 रजतपदकानि, 23 कांस्यपदकानि च समेत्य आहत्य 61 पदकानि राष्ट्रस्य कृते उपायनीकृतानि। प्रधानमन्त्रिणा निजसम्बोधने क्रीडकानां कठोरपरिश्रमस्य प्रशंसा विहिता, तेषां समुज्ज्वलभविष्यस्य कृते शुभकामनाः चापि प्रदत्ताः। एक गर्व की बात है कि देश आप सभी की मेहनत से एक प्रेरणादायक उपलब्धि के साथ आजादी के अमृत काल में प्रवेश कर रहा है। साथियों, बीते कुछ हफ्तों में देश ने खेल के मैदान में 2 बड़ी उपलब्धियां हासिल की हैं। कॉमनवेल्थ गेम्स में ऐतिहासिक प्रदर्शन के साथ साथ देश ने पहली बार चेस ओलंपियाड का आयोजन किया। न सिर्फ सफल आयोजन किया है, बल्कि चेस में अपनी समृद्ध परंपरा को जारी रखते हुए श्रेष्ठ प्रदर्शन भी किया है। राष्ट्रमण्डलक्रीडासु अस्मिन् पर्याये नूतनक्रीडासु अपि क्रीडकानाम् उत्कृष्टप्रदर्शनं दृग्गोचरितम्। एतत् सर्वं निध्याय प्रधानमन्त्री उक्तवान् यत् एतेन अभूतपूर्वप्रदर्शनेन युवजनेषु नवीनक्रीडाः प्रति रुचिवर्धनं भविष्यति। पिछली बार की तुलना में इस बार हमने 4 नए खेलों में जीत का नया रास्ता बनाया है।
लॉन बाउल्स से लेकर एथलेटिक्स तक अभूतपूर्व प्रदर्शन रहा है। इस प्रदर्शन से देश में नए खेलों के प्रति युवाओं का रुझान बहुत बढ़ने वाला है। प्रधानमंत्री उक्तवान् यत् अस्मिन् पर्याये कतिपय क्रीडकाः विरोधिदलं पूर्णसामर्थ्येन विरोधितवन्तः। एषः प्रयत्नः अपि पदकात् न्यूनः नास्ति। इस बार का जो हमारा प्रदर्शन रहा है उसका ईमानदार आकलन सिर्फ मेडल की संख्या से संभव नहीं है। हमारे कितने खिलाड़ी इस बार नेक टू नेक कम्पीट करते नजर आए, ये भी अपने आप में किसी मेडल से कम नहीं है। देशस्य स्वतन्त्रता संग्रामस्य गाथां प्रतिगृहं प्रापयितुं दूरदर्शनेन एका विशिष्ट धारावाहिनी स्वराज भारत के स्वतंत्रता संग्राम की समग्र गाथा इत्येषा निर्मिता अस्ति। 75 एतस्याः धारावाहिन्याः प्रसारणम् अद्य प्रभृति दूरदर्शनस्य डीडी नेशनल वाहिन्या प्रत्येकस्मिन् रविवासरे रात्रौ 9:00 10 वादनपर्यन्तं भविष्यति। एषा धारावाहिनी मंगलपाण्डे, रानी लक्ष्मीबाई, भगत सिंह सदृशानां स्वाधीनता नायकानां गौरवगाथाभिः संवलिता भविष्यति। आगच्छन्तु अवश्यमेव अवलोकयन्तु च दूरदर्शनस्य विशिष्टाम् एतां प्रस्तुतिं। समृद्धि का प्रसार किया। जर्मनी देशस्य हैम्बर्ग नगरे जलवायु परिवर्तनस्य समाह्वानानां समाधानार्थं 500 जनाः विरोध प्रदर्शनम् आचरितवन्तः। प्रदर्शनकारिभिः रेलमार्गः अपि अवरुद्धः कृतः। प्रदर्शनकारिणां याचना अस्ति यत् सर्वकारः चरणबद्धरीत्या जीवाश्मेन्धनेषु निर्भरतां समापयेत्। हैम्बर्ग आरक्षिबलेन रेलमार्गस्य अवरुद्धकर्तॄणां प्रदर्शनकारिणाम् अपसारणाय प्रयासः कृतः। स्वाधीनतायाः 75 वर्षपूर्त्यवसरे समस्ते अपि देशे अमृतमहोत्सवत्वेन नैके राष्ट्रभक्तिपराः कार्यक्रमाः उत्साहपूर्वकम् अनुष्ठीयमानाः सन्ति। अस्मिन् एव प्रसंगे दिल्ली संस्कृताकादम्या अपि साहित्यसप्ताहत्वेन स्वतन्त्रता दिवसम् उपलक्ष्य नैके कार्यक्रमाः आयोज्यमानाः सन्ति। अत्र क्रमे अकादम्या ह्यः दिल्ल्याः पीतमपुरा स्थिते दिल्ली हाट स्थले एकं विशिष्टम् अखिल भारतीय संस्कृत कवि सम्मेलनम् आयोजितम्। अस्मिन् सम्मेलने समस्त देशात् समागतैः संस्कृत कविभिः राष्ट्रभक्तिपूर्णाः कविताः जनसम्मुखम् उपस्थापिताः। राष्ट्ररक्षार्थं संस्कृत संवर्धनार्थं च युवजनाः प्रेरिताः। अपरत्र च स्वरतृष्णा इति संस्कृतवाद्यवृन्देन विभिन्नक्षेत्रीय लोकगीतानां संस्कृतभाषायाम् अनुद्य सङ्गीतमयानि गीतानि स्वरलयतालपूर्वकं प्रस्तुतानि। कार्यक्रमे महर्षि वेदव्यास गुरुकुलस्य छात्रैः संस्कृत राष्ट्रभक्तिपूर्णं गीतमयं प्रयाणं कृत्वा राष्ट्रभक्तिमयं वातावरणं निर्मितम्। भारतीय बैडमिंटन क्रीडिका पीवी सिन्धुः आघातकारणात् विश्व बैडमिंटन नायक स्पर्धा श्रृंखलायाः बहिर्भूता। सिन्धुः गुल्फाघातकारणात् प्रतियोगितातः बहिर्गन्तुं निर्णीतवती। ध्यानास्पदमस्ति यत् वारद्वयम् ओलम्पिक पदक विजेत्री सिन्धुः सद्यः सम्पन्नासु राष्ट्रमण्डल क्रीडासु महिलैकलवर्गे स्वर्णपदकं जितवती। राष्ट्रमण्डल क्रीडायां निर्णायके द्वन्द्वे सिन्धुः आघातानन्तरम् अपि खेलितवती। विश्व बैडमिंटन नायक स्पर्धा श्रृंखला अस्य मासस्य 21 दिनांकतः आरप्स्यते। एषा श्रृंखला च एतस्य मासस्य 28 दिनांकं यावत् प्रवर्तिष्यते। भारतीय ओलंपिक संघेन शनिवासरे दिल्ल्याम् आयोजिते एकस्मिन् कार्यक्रमे बर्मिंघम राष्ट्रमण्डल क्रीडासु भव्य प्रदर्शनं कृत्वा स्वदेशं प्रत्यागतं भारतीय दलं सम्मानितम्। एतस्मिन् सम्मान समारोहे संघस्य कार्यकारी अध्यक्षः अनिल खन्ना, संघ महासचिवः राजीव मेहता च उपस्थितौ आस्ताम्। ध्यानास्पदम् अस्ति यत् भारतीय दलेन बर्मिंघम राष्ट्रमण्डल क्रीडासु देशाय आहत्य 61 पदकानि अर्जितानि, यत्र 22 स्वर्णपदकानि, 16 रजतपदकानि, 23 कांस्यपदकानि च आसन्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।